नमोऽस्तु देवि वाराहि जयैकारस्वरूपिणि जपित्वा भूमिरूपेण नमो भगवतः प्रिये। जय क्रोडास्तु वाराहि देवि त्वाञ्च नमाम्यहम्। जय वाराहि विश्वेसि मुख्यवाराहि ते नमः। मुख्यवाराहि वन्दे त्वम् अन्धे अन्धिनि ते नमः। सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः। नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिणि ते नमः। रुन्धे रुन्धिनि वन्दे त्वां नमो देवी तु मोहिनी। अलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धव सर्वमेतद्धि जातम्। मनश्चेन्न लग्नं गुरोरङ्घ्रिपत्नी ततः किं ततः किं ततः किं ततः किम्। अलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धव सर्वमेतद्धि जातम्। मनश्चेन्न लग्नं गुरोरङ्घ्रिपत्नी ततः किं ततः किं ततः किं ततः किम्। अलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धव सर्वमेतद्धि जातम्। मनश्चेन्न लग्नं गुरोरङ्घ्रिपत्नी ततः किं ततः किं ततः किं ततः किम्। अलत्रं